नमो नमः। अद्य पुनः वारमेकं भवतां समेषां ज्योतिषशास्त्रानुरागिणां छात्राणाम् अध्येतॄणां श्रोतृवर्गाणाम् अस्याम् ई-पाठशालायां हार्दिकं स्वागतम् अभिनन्दनं च अस्ति। भो मित्राणि, अद्य वयं ज्योतिषगणितस्य द्वितीये पत्रे एकादशे पाठे स्पष्टीकरणे फलोपपत्तिः इति विषयमधिकृत्य किञ्चित् पठिष्यामः। निर्धारितः ग्रन्थः वर्तते सिद्धान्तशिरोमणेः गोलाध्यायः। जानन्ति भवन्तः ज्योतिषशास्त्रे ग्रहस्पष्टीकरणं मुख्यं वर्तते। यतोहि ज्योतिषशास्त्रं कालविधायकं शास्त्रं वर्तते। शुभाशुभकालस्य विधानम् एव अस्य शास्त्रस्य मुख्यं प्रयोजनं वर्तते। स च कालः शुभाशुभलग्नाधीनः, तच्च लग्नं स्पष्टग्रहाधीनम्। अतः ज्योतिषशास्त्रस्य सर्वेषां विषयाणां मूले ग्रहस्पष्टीकरणम् एव वर्तते। उक्तं हि आचार्यभास्करेण ज्योतिषशास्त्रफलं पुराणगणकैः आदेश इत्युच्यते, नूनं लग्नबलाश्रितः पुनरयं तत्स्पष्टखेटाश्रयम्। अर्थात् सर्वमपि फलं स्पष्टखेटाश्रयम् एव वर्तते। ग्रहस्पष्टीकरणस्य आदौ एव आचार्येण उक्तं यत् यात्रा विवाहोत्सवजातकादौ खेटैः स्फुटेरैव फलस्फुटत्वम्। अतः ग्रहस्पष्टीकरणं कथं भवति, तत्र कीदृशानां फलानां संस्कारः भवति, कथं मध्यमग्रहात् ग्रहस्य स्पष्टीकरणं विधीयते इत्येतेषां सर्वेषां विषयाणाम् अध्ययनम् अस्मिन् पाठे भविष्यति। अतः पाठस्यास्य सन्ति निम्नलिखितानि कानिचन विशिष्टानि उद्देश्यानि। तद्यथा अस्य पाठस्य पठनेन सर्वे छात्राः ग्रहस्पष्टीकरणे फलज्ञानविषये निपुणताम् अवाप्स्यन्ति। कीदृशं फलं, कथं तस्य संस्कारः मध्यमग्रहे भवति इति पक्षे छात्राः दक्षाः भविष्यन्ति। ग्रहस्पष्टीकरणप्रक्रियायां मध्यमग्रहात् स्पष्टग्रहं प्रति सोपानक्रमे फलस्य ज्ञानमपि तेषां कृते भविष्यति। अथ च ग्रहस्पष्टीकरणप्रक्रियायां फलस्य क्षेत्रात्मकवास्तविकस्थितिप्रतिपादनेपि तेषां सामर्थ्यं भविष्यति। मध्यमग्रहे मन्दफलसंस्कारेण ग्रहः मन्दस्फुटः भवति, तथा मन्दस्फुटे ग्रहे शीघ्रफलसंस्कारेण ग्रहः स्पष्टः भवति इति कृत्वा तेषां सर्वेषां विषयाणां ज्ञानम् अस्य पाठस्य पठनेन भविष्यति। तत्र आदौ विचारणीयः विषयः वर्तते यत् किमिदं फलं, फलसंस्कारः कथं प्रयोक्तव्यः। फलादिसंस्कारेण ग्रहाः दृश्ययोग्याः भवन्ति इति धिया सर्वप्रथमं प्रश्नोऽयं सामान्यतया समुदेति यत् फलं नाम किम्। वस्तुतः मध्यमस्पष्टग्रहयोः यदन्तरं तदेव फलसंज्ञकं ज्योतिषशास्त्रे उच्यते। इदं हि फलं प्रायेण द्विविधं वर्तते, मन्दफलं शीघ्रफलं च। तयोः साधनं मन्दप्रतिवृत्त नीचप्रतिवृत्त शीघ्रप्रतिनिचोच्चवृत्तद्वारा भवति। अतः इदं फलं तावत् तस्य साधनं मिश्रभङ्गिद्वारा अस्माभिः विधीयते। मिश्रभङ्गी इत्युक्ते कक्षा प्रतिवृत्तयोः सम्पातेन या भङ्गी निर्मीयते तया भङ्ग्या अस्य निर्माणं भवति। ययोः मन्दशीघ्रफलयोः संस्कारेण मध्यमग्रहाः स्पष्टताम् उपयान्ति। भूमित्राणि, अहर्गणेन साधिताः ग्रहाः मध्यमाः भवन्ति, ते च मध्यमार्कोदयकालिकाः निरक्षोदयदेशे सन्नाः भवन्ति। भास्कराचार्येण उदयांतरसंस्कारेण निरक्षदेशीयाः ग्रहाः लङ्कादेशीयाः भवन्ति, किञ्च पूर्वापरदेशान्तरेण स्वनिरक्षदेशीयमध्यमार्कोदयकालिकास्ते भवन्ति। तदनन्तरं भुजान्तरसंस्कारेण मध्यमार्कोदयकालिकाः ग्रहाः स्फुटार्कोदयकालिकाः भवन्ति। अतएव चरसंस्कारेण ते स्फुटार्कोदयकालिकाः ग्रहाः
स्वदेशीयाः सूर्योदयकालिकाः ग्रहाः जायन्ते। अत्र किं विचारणीयः यत् संस्कारत्रये प्रमुखे कृतेपि तेषां मध्यमत्वम् एव भवति, यतोहि दृक्तुल्यता तत्र न संभवति। स्पष्टग्रहः एव दृक्तुल्यः भवति। अथ मध्यमग्रहः स्पष्टः कथं न भवति, यद्वा स्पष्टग्रहः मध्यमग्रहात् भिन्नः कथं भवति, अस्याः जिज्ञासायाः समाधानं कुर्वद्भिः सिद्धान्तज्ञैः मध्यमस्पष्टग्रहयोरन्तरस्य उपपत्तिः सहैतुकी प्रतिपादिता। तेषां सिद्धान्तज्ञानां कथनस्य अभिप्रायोऽयं वर्तते यत् राशिचक्रस्य भौवलयस्य वा केन्द्रं तु भूकेन्द्रमस्ति, किन्तु यस्मिन् वृत्ते ग्रहः भ्रमति तस्य केन्द्रं भूकेन्द्रं नास्ति, अपि तु भूकेन्द्रात् अन्यत्र नीचोच्च रेखायाम् अन्त्यफलज्या तुल्यांतरे तस्य केन्द्रं वर्तते। अर्थात गणितागतात् ग्रहाः यस्मिन् वृत्ते अभीष्टस्थाने न दृश्यन्ते, यत्र दृश्यन्ते तत् स्पष्टग्रहस्थानं विद्यते। मध्यमग्रहस्तु कक्षावृत्ते सदा समानगत्या भ्रमति, अतः भूस्थितः द्रष्टा स्पष्टग्रहं मध्यतुल्यं न पश्यति। अतएव अस्मिन् वृत्ते मध्यस्पष्टग्रहयोरन्तरमिदं फलसंज्ञकं भवति। तत्फलं मन्दशीघ्रफलसंज्ञकत्वात् द्विविधं भवति, येन संस्कारद्वयेन मध्यमग्रहाः स्पष्टाः भवन्ति। मन्दफलं नाम मन्दफलोच्चाकर्षणेन ग्रहगतौ यदन्तरं तदेव मन्दफलम्। अनेन मन्दफलेन संस्कृतौ शुद्धौ सूर्यचन्द्रौ स्पष्टौ जायेते। यतोहि मान्दं कर्मैकमर्केन्दोः इति नियमः वर्तते। सूर्यचन्द्रयोर्मध्ये केवलं मन्दफलस्य एव संस्कारः भवति। अन्ये च ये भौमादिपञ्चताराग्रहाः सन्ति तेषां कृते मन्दफलसंस्कारेण स्पष्टत्वं न समायाति, अतः तेषां भौमादिग्रहाणां मन्दस्पष्टादीनां पुनः स्पष्टीकरणार्थं शीघ्रफलसंस्कारः विधीयते। भारतीय ज्योतिषशास्त्रे कक्षावृत्तीयाः ग्रहाः गृह्यन्ते, किंच कक्षावृत्ते मध्यमग्रह स्पष्टमन्दस्पष्टग्रहयोरन्तरं मन्दफलसंज्ञकम् इत्युच्यते। एवञ्च शीघ्रफलं नाम शीघ्रोच्चात् आकर्षणेन ग्रहगतौ यदन्तरम् आयाति तदेव शीघ्रफलं भवति। अतः शीघ्रफलस्य संस्कारः भौमादिपञ्चग्रहेषु दीयन्ते। यतोहि भौमादयः ग्रहाः स्वकक्षासु सूर्यस्य प्रदक्षिणां कुर्वन्ति, भूपृष्ठाश्च वयं भूमेः स्वाङ्गभ्रमणेन परिवर्तिताः सन्तः तान् ग्रहान् पश्यामः, तेन भौमादिग्रहेषु द्वयोः मन्दफलशीघ्रफलयोः संस्कारौ क्रियेते, तेन ते ग्रहाः स्पष्टाः जायन्ते। अतएव विषयस्मिन् आचार्य भास्करेण सिद्धान्तशिरोमणेः गोलाध्याये निरूपितं यत् भूमेर्मध्ये खलु भवलयस्यापि मध्यं यतः स्यात् यस्मिन् वृत्ते भ्रमति खचरो नास्य मध्यं कुमध्ये भूस्थो द्रष्टा न हि भवलये मध्यतुल्यं प्रपश्येत् तस्मात् तज्ज्ञैः क्रियत इह तद्दोः फलं मध्यखेटे। विचारयामः। तत्र पाठेऽस्मिन् विविधानि पारिभाषिकपदानि सन्ति। यथा भौवलयः, भौवलयं नाम क्रान्तिवृत्तं, तस्य निर्माणं कदम्बस्थानात् 90 अंशेन भवति, जानन्ति भवन्तः। तस्मिन्नेव क्रान्तिवृत्ते ग्रहस्थानम् अस्माभिः साध्यते, तस्मिन्नेव क्रान्तिवृत्ते सूर्यबिम्बस्य भ्रमणं भवति इति नियमः वर्तते। अपरः मध्यखेटः। मध्यखेटो नाम मध्यमग्रहः, अर्थात आहारगणेन अनुपातेन आगतः ग्रहः मध्यग्रहः भवति। वृत्तं जानन्ति भवन्तः। भूकेन्द्रम् अस्ति, भूमेः पिण्डः गोलाकारः, तस्य मध्यं भूकेन्द्रं। ज्योतिषशास्त्रे द्विविधं केन्द्रं वर्तते। एकं भूकेन्द्रं, तस्य गर्भीयं केन्द्रम् एकं भवति, एकं पृष्ठीयं केन्द्रं भवति। ज्या भवति चापस्य एकप्रान्तात् अन्यप्रान्तगतव्यासरेखोपरि कृतो लम्बः, तस्य चापस्य ज्या उच्यते। कोटिज्या ज्ञानमपि चापस्य एकप्रान्तात् अन्यप्रान्तगतव्यासरूपो चापान्तरप्रान्तात् तस्य चापस्य कोटिज्या भवति।
ज्याकोटिज्ययोः मध्ये भुजकोट्योः सम्बन्धः वर्तते। अतः एतादृशाः पारिभाषिकशब्दाः अत्र प्रयुज्यन्ते इति भवद्भिः सर्वदा मनसि ध्येयम्। पश्यन्तु भवन्तः, इयं प्रक्रिया ग्रहस्पष्टीकरणस्य अत्यन्तं प्राचीना, अत्यन्ता सुदीर्घा वर्तते। आदौ ज्योतिषशास्त्रे अहर्गणस्य साधनं क्रियते, तदनन्तरम् अहर्गणेन समानीताः मध्यमग्रहाः भवन्ति। तत्र अहर्गणद्वारा त्रैराशिकानुपातेन अस्माभिः मध्यमग्रहस्य साधनं क्रियते। अनुपातः वर्तते यथा स्वभगणाभ्यस्तो दिनराशिः कुवाशरैः विभाजितो मध्यगत्या भगणादिर्ग्रहो भवेत्। अर्थात् अहर्गणेन त्रैराशिकानुपातेन तस्य मध्यमग्रहस्य साधनं कर्तुं शक्यते। तदनन्तरं तस्मिन् मध्यमग्रहे, तत्र मध्यमग्रहे इत्युक्ते उदयांतर देशांतर चरांतरादयः संस्काराः विधीयन्ते। तदनन्तरं ते ग्रहाः स्वदेशीयाः मध्यमग्रहाः भवन्ति। तदनन्तरं तत्र फलसंस्कारः विधीयते। फलसंस्कारश्च द्विविधः, मन्दफलसंस्कारः, शीघ्रफलसंस्कारः। अतः इयं परम्परा अत्यन्तं प्राचीना वर्तते। तत्र मध्यमग्रहे कदाचित् मन्दफलस्य, शीघ्रफलस्य वा धनं करणं, कदाचित् ऋणं करणं। तदानीं धनकरणेन ऋणकरणेन यत् फलं समायाति तत् स्पष्टग्रहतुल्यं भवति इति ज्योतिषशास्त्रीयस्य सिद्धान्तस्य मतं वर्तते। अतएव आचार्येण उक्तं यद् भूमेर्मध्ये खलु भवलयस्यापि मध्यं यतः स्यात् यस्मिन् वृत्ते भ्रमति खचरो नास्ति मध्यं कुमध्ये भूस्थो द्रष्टा न हि भवलये मध्यतुल्यं प्रपश्येत् तस्मात् तज्ज्ञैः क्रियत इह तद्दोः फलं मध्यखेटे। यदि एतद् भपञ्जरे अश्विन्यादीनां यानां वलयं तद् भूमेः समन्तात् सर्वत्र तुल्यन्तरे वर्तते, तस्य मध्यं कुमध्ये भवति। परन्तु यस्मिन् वृत्ते ग्रहः भ्रमति तस्य मध्यं कुमध्ये न, तद् भूमेः समन्तात् समानान्तरं न इत्यर्थः। अतः भूस्थो द्रष्टा भवलये मध्यसमस्थाने ग्रहं न पश्यति, अन्यत्र पश्यति। ततो भवलये यदन्तरं तद्ग्रहस्थफलम् इत्यर्थात् उक्तं भवति यत् तस्मात् तज्ज्ञैः क्रियत इह तद्दोः फलं मध्यखेटे इति। यदि व्याख्यादृष्ट्या विचारयामः तस्मिन् भूमेः अर्थात् पृथिव्याः मध्ये केन्द्रे निश्चयेन राशिवलयस्य नक्षत्रवलयस्य केन्द्रं वर्तते, परन्तु यस्मिन् वृत्ते भ्रमति खचरः तस्य मध्ये अयं रविः ग्रहः न भ्रमति। अतः भूमिमध्ये केन्द्रे द्रष्टा भवति, परन्तु राशिवृत्तस्य मध्ये स समानतुल्यदूरत्वेन ग्रहस्य दर्शनं न करोति इति कृत्वा मध्यमग्रहात् ज्योतिर्विद्भिः तत्र कश्चन भुजफलसंस्कारः क्रियते इत्यत्र तत् इत्युक्तेन तस्य दोः भुजमिति ज्ञेयम्। एतेन भुजफलसंस्कारेण मध्यमग्रहः संस्कृतः सन् स्पष्टग्रहः भवति। आशयः वर्तते यत् राशिचक्रस्य कक्षावृत्तस्य केन्द्रं भूकेन्द्रं, परन्तु यस्मिन् वृत्ते ग्रहः भ्रमति तस्य केन्द्रं भूकेन्द्रात् नीचोच्चरेखायाम् अन्त्यफलज्या तुल्यांतरे भवति। एतस्मात् कारणात् भूस्थितो द्रष्टा स्पष्टग्रहं मध्यतुल्यं न पश्यति। तत्र मध्यमस्पष्टग्रहयोरन्तरमिदं फलसंज्ञकं स्पष्टार्थं भवति। यथा क्षेत्रेऽस्मिन् पश्यन्तु भवन्तः, अस्मिन् क्षेत्रे एकं भूकेन्द्रमस्ति, क इति भूकेन्द्रं, के इति प्रतिवृत्तकेन्द्रं, किञ्च तत्र क स्थानात् क ग्रहतुल्यं भूकेन्द्रात् ग्रहोपरिगतं सूत्रं वर्तते। तद् ग्रह प्रतिवृत्ते ग्रहस्थानं, म कक्षावृत्ते मध्यमग्रहस्थानं। अत्र उभयोः तावत् म च क त्रिभुजे च क केन्द्रज्या अस्ति, म च केन्द्रकोटिज्या वर्तते, क म त्रिज्या वर्तते। अतः मग्र ल त्रिभुजे यदि ग्रल भुजफलज्ययोः अनुपातः विधीयते तर्हि ग्रल भुजफलज्या मल कोटिफलज्या मग्र अन्त्यफलज्या। अतः म च क ग्रमल त्रिभुजयोः साजात्यात्
अत्र त्रैराशिकानुपातो विधीयते यत् ज्या कौम त्रिज्यया यदि चौक केन्द्रज्या लभ्यते तदा ज्या मगर अन्त्यफलज्या किमिति। अनुपातेन अस्माभिः केन्द्रज्या अन्त्यफलज्यया गुणिता त्रिज्यया भाजिता भुजफलज्या प्राप्यते। तस्याः ज्यायाः चाप विधानम् यदि क्रियते तर्हि अस्याः चापमेव भुजफलरूपं भवति। अनेन प्रकारेण कोटिफलस्य ज्ञानम् अपि कर्तुं शक्यते। ज्योतिषशास्त्रस्य सिद्धान्तपरम्परायाम् इदं भुजफलमेव सिद्धान्तज्ञैः मन्दफलं स्वीकृतम्। अत्र विशिष्टं वर्तते किञ्चित् यत् वेदादीनां यत् परमं मन्दफलं लभ्यते तज्ज्या एव मन्दान्त्यफलज्या भवति। मन्दान्त्यफलज्या व्यासार्धेन उत्पन्नं वृत्तं मन्दनिचोच्चवृत्तं यद्भवति तत्परिधिरेव मन्दपरिधिः भवति। अनेनैव प्रकारेण वेदादीनां यत् परमं शीघ्रफलम् उपलभ्यते तज्ज्या शीघ्रान्त्यफलज्या भवति। शीघ्रान्त्यफलज्या व्यासार्धेन उत्पन्नं वृत्तं शीघ्रनीचोच्चवृत्ताख्यं यद्भवति तत्परिधिरेव शीघ्रपरिधि इति नाम्ना व्यवह्रियते। मन्दशीघ्रफलवशात् मन्दशीघ्रपरिध्यंशानां ज्ञानम् अस्माभिः कर्तुं शक्यते। तत्र कक्षाप्रतिवृत्तयोः रचना कथं कर्तव्या किंच तस्य मन्दशीघ्रोच्चज्ञाने मंदोच्चात् मध्यमग्रहावधि मंदकेन्द्रम शीघ्रोच्चात् शीघ्रकेन्द्रम मंदकेन्द्रम शीघ्रकेन्द्रं च विज्ञाय भुजकोटि ज्ञानपूर्वकं तत्र त्रिभुज नियमानुसारेण करणज्ञानं विधाय मंदशीघ्रपरिध्यंश ज्ञानपूर्वकं मंदशीघ्रफलयोः ज्ञानं विधीयते। ययोः संस्कारेण मध्यग्रहाः स्पष्टत्वम् उपयान्ति। मंदफल संस्कारेण मध्यमग्रहाः मंदस्पष्टाः जायन्ते तथा मंदस्पष्टग्रहेषु शीघ्रफल संस्कारेण ग्रहाः स्पष्टाः भवन्ति। अतः सूर्यचन्द्रौ शीघ्रोच्चाभावात् मंदफलस्य संस्कारेण स्फुटौ भवतः किन्तु भौमादयो ग्रहाः शीघ्रोच्चात् स्वस्वकक्षासु सूर्यस्य प्रदक्षिणां कुर्वन्ति इति कृत्वा तस्य भूमेः स्वाङ्गभ्रमणेन परिवर्तिताः दृश्यन्ते। अतः भौमादिग्रहेषु मंदफल शीघ्रफल संस्कारो क्रियेते। अत्र एकैकं तावत् किं मंदफलमस्ति किं शीघ्रफलमस्ति इति विवेचनं प्रस्तूयते। मंदफलमस्ति ग्रहस्पष्टीकरणोपमे अनिवार्य विषयः। सूर्यचन्द्रौ स्फुटौ स्यातां मान्देनैकेन कर्मणा इत्युक्त्या सूर्यचन्द्रौ केवलं मंदफलसंस्कारेणैव स्फुटौ भवेताम्। तत्र मंदफलानयन प्रसंगे सूर्यचन्द्रयोः साधने मध्यमस्पष्टयोरन्तरं तथा भौमादीनां साधने मंदमध्यमस्पष्टयोरन्तरं मंदफलं भवति। भास्कराचार्येण सिद्धान्तशिरोमणौ गणिताध्यायस्य स्पष्टाधिकारे अस्य मंदफलस्य चर्चा विहिता वर्तते। मंदफलं नाम मध्यम मंदस्पष्टग्रहयोरन्तरं मध्यम मंदस्पष्टग्रहयोरन्तरं नाम मंदफलम्। अतः सिद्धान्तशिरोमणौ गणिताध्यायस्य स्पष्टाधिकारे मंदफलानयन विषये तत्रोक्तम् आचार्येण स्वेनाहते परिधिना भुजकोटिजीवे यांशैहते च भुजकोटिफलाः वये स्तः त्रिज्योद्धृते च यदि वान्त्यफलज्जकाघ्नौ त्रिज्योद्भवं यवं फलमिहान्त्यफलस्य जीवा। यदि क्षेत्ररचना प्रकारेण अस्य उपपत्तिः दृश्यते तर्हि द्रष्टव्यं क्षेत्रमिदम्। अस्मिन् क्षेत्रे मंदफलस्य कीदृशं स्वरूपं कीदृक्स्वरूपं भवति इति ज्ञानम् अस्माभिः क्षेत्रपरिचयात् भवितुमर्हति। अस्मिन् क्षेत्रे भूकेन्द्रमस्ति प्रतिकेन्द्रमस्ति मंदान्त्यफलज्या वर्तते प्रतिवृत्ते ग्रहस्य स्थानं प्रतिविच्चे उच्चस्थस्थानं नीचस्थानं कक्षावृत्तं कक्षावृत्ते मध्यमग्रहस्य स्थानम् एते सर्वेपि विषयाः अत्र निबद्धाः सन्ति। एकस्मिन् एव क्षेत्रे चतुर्षु पदेषु मंदफलस्य कीदृक्स्वरूपं भवति कुत्र अपचयः कुत्र उपचयः यथा भूकेन्द्रात् ग्रहस्थानपर्यन्तं भूग्रहरेखा इयं रेखा मंदकर्णपदेन उच्यते। किंच भूग्रहरेखा कक्षावृत्ते यत्र लगति स कक्षावृत्तीय मंदस्पष्टो ग्रहः ग्रहबिन्दोः ऊनी रेखायाः समानान्तरा ग्रहपरेखा। एवं प्रकारेण भूप मल ग्रह त्रिभुजयोः साजात्यात् अनुपातः विधीयते। यदि भूमा त्रिज्यया
भूपकेन्द्रज्या लभ्यते तदा मग्र अन्तिफलज्जया किमिति तत्र अस्माभिः केन्द्रज्या अन्तफलज्जया गुणिता त्रिज्यया भाजिता भुजफलज्जया जायते तस्य चापं भुजफलं भवति। भुजफलवशादेव कोटिफलस्यापि ज्ञानम् अस्माभिः कर्तुं शक्यते। भास्कराचार्येण भिन्नरीत्या भुजकोटिफलानयनं कृतम् अनुपातद्वारा। यदि भांशैः केन्द्रज्या लभ्यते तदा मन्दपरिध्यंशैः किं फलम् इति जातं भुजफलज्या। तत्र षष्ट्युत्तरत्रिशतांशैः केन्द्रज्या लभ्यते तर्हि मन्दपरिध्यंशैः किमिति अभीष्टभुजफलज्या प्राप्यते। अथ भुजफलस्य ज्यायाः अस्माभिः फलस्य ज्याकरणं ज्यायाः अचापकरणं सरलतया सिद्धान्तरीत्या भवितुमर्हति। मृदुदोः फलस्य चापं बुधाः मन्दफलं वदन्ति इत्युक्ता भुजफलमेव मन्दफलं स्वल्पान्तरात् स्वीक्रियते। परन्तु मन्दोच्चवृत्ते चलितः मन्दस्पष्टग्रहः उच्चाकर्षणेन कक्षावृत्ते मध्यमग्रहात् पृष्ठतो अवलोक्यते। अत्रैव मध्यममन्दस्पष्टग्रहयोरन्तरं मन्दफलं भवति इति निर्णीतम्। सूर्यसिद्धान्ते अत एव मन्दफलविषये प्रतिपादितम् अस्ति यत् तद्गुणे भुजकोटिज्ये भगणांश विभाजिते तद्भुजज्या फलधनुर्मान्दं लिप्तादिकं फलम्। इदं मन्दफलं मध्यमग्रहे कदाचित् योज्यं कदाचित् वियोज्यं। सूर्यसिद्धान्तानुसारेण तु अजादिकेन्द्रे सर्वेषां शीघ्रे मान्दे च कर्मणि दृढं ग्रहाणां लिप्तादि तुलादावरणमेव च। मेषादि षड्राशिषु स्थिते केन्द्रे एतत् मन्दफलं मध्यग्रहे योज्यम् उतवा तुलादि षड्राशिषु स्थिते केन्द्रे एतत् मन्दफलं मध्यमग्रहात् वियोजनीयं। तदानीम् अस्माकं फलस्य स्पष्टग्रहस्य प्राप्तिः भवति। अतः मन्दोच्चमिति त्रिराशि योज्यते कर्कादिकेन्द्रं वियोज्यते मकरादिकेन्द्रं भवति। शीघ्रफलस्य स्वरूपं पश्यामः। कक्षावृत्ते मन्दस्पष्टस्पष्टग्रहयोरन्तरं शीघ्रफलम् अर्थात स्पष्टकेन्द्र मन्दकेन्द्रयोरन्तरं शीघ्रफलं। यथा मन्दस्पष्टवृत्ते कक्षावृत्तस्थं मध्यग्रहं केन्द्रं मत्वा मन्दान्तिफलज्या व्यासार्धेन मन्दोच्चवृत्तं क्रियते तथैव अत्रापि कक्षावृत्तस्य मन्दस्पष्टग्रहं केन्द्रं मत्वा शीघ्रान्तिफलज्या व्यासार्धेन शीघ्रोच्चवृत्तं विधेयम्। शीघ्रकेन्द्रम् अनुलोमं गति दृष्ट्वा दृश्यगृहम् अस्माभिः कल्प्यते। भूकेन्द्रात् ग्रहस्थानपर्यन्तं गतं सूत्रं शीघ्रकरणः कक्षावृत्ते यत्र लगति तत्र स्फुटग्रहः शीघ्रकेन्द्रात् त्रयादपि मध्यमेव भवते। अतः भास्कराचार्येण शीघ्रफलानयनविषये गणिताध्याये प्रोक्तं वर्तते। आग्दो फलात् संगुणितात् त्रिमौर्व्याः घातात् भुजज्यान्त्यफलज्ययोर्वा कर्णोद्धताद्यत् सममेव लब्धं तत्कार्मुकं शीघ्रफलं ग्रहाणाम्। क्षेत्र रचना दृष्ट्या भवतु ज्ञातुं शक्यते। यथा क्षेत्रं मन्दफले वर्तते यादृशी रीतिः मन्दफल साधने वर्तते सा एव रीतिः शीघ्रफल साधने भी प्रयुक्ता वर्तते। तत्र मन्दान्तिफलज्जया मन्दनीचोच्चवृत्तं गृह्यते अत्र शीघ्रान्तिफलज्जया शीघ्रनीचोच्चवृत्तस्य ग्रहणं भवति। अतः उपपत्तिदृष्ट्या ज्ञातुं शक्यते यत् प्रतिवृत्ते शीघ्रप्रतिवृत्ते वा ग्रहस्थानं कक्षावृत्ते मन्दस्पष्टग्रहः कक्षावृत्ते स्पष्टग्रहः शीघ्रकरणः शीघ्रान्तिफलज्या शीघ्रभुजफलम् एवं सर्वेपि विषयाः अत्र क्षेत्रद्वारा अस्माभिः ज्ञातुं शक्यते। भूमित्राणि अस्मिन् क्षेत्रे भू म प म ग्र ल त्रिभुजयोः साजात्यात् त्रैराशिकानुपातो विधीयते यत् यदि भूमा त्रिज्यया भूपा शीघ्रकेन्द्रज्या लभ्यते तदा मग्र शीघ्रान्तिफलज्जया किमिति अस्माभिः ग्रल शीघ्रभुजफलज्या लभ्यते। अतः त्रैराशिकानुपातेन त्रिज्यायां यदि शीघ्रकेन्द्रज्या तर्हि शीघ्रान्तिफलज्यायां किमिति अत्र अस्माभिः शीघ्रभुजफलज्या लभ्यते। अस्याश्चापं शीघ्रभुजफलं मन्दफलवद्भवति। पुनश्च यदि भूग्रल भूस्प म त्रिभुजयोः साजात्यात् अनुपातो विधीयते स्पष्ट शीघ्रानयनाय तर्हि भूम शीघ्रकरणेन ग्रल शीघ्रभुजफलं लभ्यते तदा भूम त्रिज्यया किं फलम् इति स्पष्ट शीघ्रफलज्या प्राप्यते। अतः शीघ्रफलज्यायाः मानं समायाति।
शीघ्रभुजफलस्य स्वरूपोत्थापनेन अस्माकं पार्श्वे एतत् फलं समायाति यत् शीघ्रकेन्द्रज्या शीघ्रान्तफलज्या त्रिज्या एतासां गुणनं कर्तव्यं। किञ्च त्रिज्या गुणितशीघ्रकरणेन भागदानेन शीघ्रफलज्या लभ्यते, तर्हि शीघ्रफलज्यायाः चापम् अस्माभिः शीघ्रफलं विधीयते। अथ यदि शीघ्रफलज्यायाः कथंचित् निवेशः कर्तव्यः, शीघ्रफलस्य संस्कारः कथं कर्तुं शक्यते इति महत्वपूर्णः विषयः वर्तते। यदि उच्चात् षड्राश्याभ्यन्तरे स्पष्टग्रहः वर्तते, मन्दस्पष्टात् स पृष्ठतः अवलोक्यते, तदा शीघ्रफलं ऋणम् अथवा च धनं भवति। यदा मेषादिकेन्द्रे शीघ्रफलं ऋणं तुलादौ च धनं भवति इति सिद्धान्तिकमतमस्ति। शीघ्रफल साधनस्य विविधाः रीतयः विविधाः पद्धतयः ज्योतिषशास्त्रे वर्तन्ते। सूर्यसिद्धान्ते शीघ्रफल साधनाय भगवता सूर्येण प्रोक्तं यत् त्रिज्याभ्यस्तं भुजफलं चलकर्ण विभाजितं लब्धस्य चापं लिप्तादि फलं शीघ्रमिदं स्मृतम् एतदाद्ये कुजादीनां चतुर्थे चैव कर्मणि मान्दं कर्मैक मर्केन्दोः भौमादीनाम् अथोच्यते। अर्थात अस्य मंदफलस्य शीघ्रफलस्य च संस्कारः केन क्रमेण कर्तव्यः इति अस्माभिः विचारणीयः। तर्हि उक्तम् आचार्येण आदौ मंदफलस्यार्धम्, आदौ सर्वादौ अर्थात मध्यमग्रहे मंदफलस्य अर्धं संस्कारं कर्तव्यम्। शीघ्रे मंदफलस्यार्धं मान्दम अर्धफलं तथा मध्यग्रहे मंदफलं सकलं सग्रम। एवं प्रकारेण आदौ शीघ्रफलस्य अन्ते च शीघ्रफलस्य संस्कारः भवति। मध्ये द्वितीय तृतीय संस्कारः मंदफलस्य भवति, प्रथम चतुर्थ संस्कारः शीघ्रफलस्य भवति। इत्थं चतुर्षु चरणेषु अयं संस्कारः विधीयते। ग्रहलाघवकारेण अपि विशेषम् उक्तं प्रांग मध्यमे चलफलस्य दलं विदध्यात् दशमाच्च मान्दमखिलं विदधीत मध्ये। एवं प्रकारेण ग्रहलाघवकारोऽपि वक्ति। अत्र विचारणीयोऽयं विषयः यत् मंदफलसाधने ज्यायाः चापयोः ज्याचापयोः तुल्यत्वात् तस्य भुजफलस्य मानमेव मंदफलं स्वीकृतं, किञ्च ज्याचापयोः अतीव सूक्ष्मान्तरत्वात् तत्र अभेदत्वेन मंदफलज्यायाः एव मंदफलस्य स्वीकारः विहितः इति कृत्वा तत्र सूर्यसिद्धान्ते शीघ्रफलस्य मतं किञ्चित् स्थूलतरं भवति। तत्र परिणयसंस्कारः तस्य मंदफलस्य शीघ्रफलस्य च परिणतिसंस्कारः अस्माभिः कर्तुं शक्यते। ग्रहलाघवकारेण शीघ्रफलसाधनाय मंदफलसाधनाय शीघ्राङ्काः मंदाङ्काः साधिताः पठिताः वर्तन्ते। तत्र त्रैराशिकानुपातेन यस्मिन् अंशे यस्मिन् केन्द्रांशे तस्य मंदाङ्कस्य शीघ्राङ्कस्य वा पतनं भवति तदनुसारेण गणनां विधाय अस्माभिः गणितीयरीत्या तस्य साधनं कर्तुं शक्यते। अतः सारांशतया अस्माभिः वक्तुं पार्यते यत् अहर्गणेन समानीतः गणितागतग्रहः स्वास्वामन्दोच्चेन शीघ्रोच्चेन यावत् अन्तरितः भवति तावदेव तेषां मन्दफलं शीघ्रफलं वा भवति। अतः तत्र ग्रहाणां मन्दशीघ्रफलयोः उत्पत्तौ कारणं ग्रहाणां कक्षा तेषां गतयश्च हेतुत्वेन वर्तन्ते। गणितागता ग्रहाः मध्यमाः परन्तु व्यवहारोपयोगिनः स्पष्टाः अपेक्षिताः, अतः तदन्तरं विज्ञाय मन्दशीघ्रफलसंस्कारः अस्माभिः कर्तव्यः। किञ्च यदा ग्रहाणां कक्षा भूकेन्द्रं नास्ति अतः अन्त्यफलज्या तुल्यांतरे ग्रहाणां कक्षा भवति इति स्वीकृतम्। अतः सैद्धान्तिकदृष्ट्या सर्वे ग्रहाः प्रतिवृत्ते सततं समानयोजनात्मकगत्या भ्रमन्ति इति कृत्वा तत्र सूर्यचन्द्रौ शीघ्रोच्चाभावात् मन्दफलस्यैव संस्कारेण स्फुटौ भवतः, किन्तु भौमादि पंचताराग्रहेषु शीघ्रफलस्यापि संस्कारः अपेक्षते। अतः एकेव संस्कारेण सूर्यचन्द्रौ संस्कारद्वयेन भौमादि पंचताराग्रहाः स्फुटाः भवन्ति। अतः भौमादि पंचताराग्रहेषु अस्कृत् संस्कारः कर्तव्यः। ग्रहस्पष्टीकरणे दृक्कर्म संस्कारः अपि महत्वपूर्णः वर्तते। यदि अस्माभिः ग्रहाणां दर्शनं कर्तव्यं तर्हि तस्य दर्शनम् अवलोकनं साधनमपि कर्तुं शक्यते।
पदभेदानुसारेण उच्चात् षड्राश्यन्तरे केन्द्रे मेषादि षड्राशिषु मन्दफलं धनं भवति, तुलादिषु ऋणं भवति। एवं प्रकारेण मन्दशीघ्रफलयोः संस्कारः कर्तव्यः, तदनुसारेण स्पष्टग्रहाः भवन्ति इति विरम्यते वाग्विद्यया। धन्यवादः।